श्री आञ्जनेयस्तोत्रम् रं रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं रं रम्यतेजं गिरिचलनकरं कीर्तिपन्सादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेदम् रं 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 राक्षसान्तं सकलविषयशं रामदूतं नमामि। खड्गहस्तं विषज्ज्वरहरणं वेदवेदामदीपम् खं खं खड्गरूपं त्रिभुवननिलयं देवतासु प्रकर्ष खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपम् खं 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 कलचक्रं सकलदिशयशं रामदूतं नमामि। इन्द्रदन्द्रं जलनिद्रिकलनं सौम्यसाम्राज्यलाभम् सिद्धयोगं नतजनसदयन् आर्यपूजार्चितारम् सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्कर्यमम् सं सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपम् सावधानं सकलविषयशं रामदूतं नमामि। रं रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं रं रम्यतेजं गिरिचलनकरं कीर्तिपन्सादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेदम् रं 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 राक्षसान्तं सकलविषयशं रामदूतं नमामि। खं खं खड्गहस्तं विषज्ज्वरहरणं वेदवेदामदीपम् खं खं खड्गरूपं त्रिभुवननिलयं देव
देवतासु प्रकर्ष खं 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 कल्पवृक्षं मणिमयमकुटं मायमाया स्वरूपम् खं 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 कलचक्रं सकलदिशयशं रामदूतं नमामि जलनिद्रिकलनं सौम्यसाम्राज्यलाभम् सिद्धयोगं नतजनसदयन् आर्यपूजार्चितारम् सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् चित्स्वरूपं सकलदिशयशं रामदूतं नमामि साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्कर्यमम् सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सावधानं सकलदिशयशं रामदूतं नमामि रं रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं रं रम्यतेजं गिरिचलनकरं कीर्तिपन्सादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेदम् रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि खं खं खड्गहस्तं विषज्ज्वरहरणं वेदवेदामदीपम् खं खं खड्गरूपं त्रिभुवननिलयं देवतासु प्रकर्ष खं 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 कल्पवृक्षं मणिमयमकुटं मायमाया स्वरूपम् कलचक्रं सकलदिशयशं रामदूतं नमामि इन्द्रदं जलनिद्रिकलनं सौम्यसाम्राज्यलाभम् सिद्धयोगं नतजनसदयन् आर्यपूजार्चितारम् सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् चित्स्वरूपं सकलदिशयशं रामदूतं नमामि
साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्कर्यमम् सामवेदं निपुणसुललितं निकृतत्वं स्वरूपं सावधानं सकलविषयशं रामदूतं रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रम्यतेजं गिरिचलनकरं कीर्तिपन्सादिवक्त्रम् रं राजयोगं सकलशुभनिधिं सप्तभेतालभेदम् रं राक्षसान्तं सकलविषयशं रामदूतं नमामि खड्गहस्तं विषज्ज्वरहरणं वेदामदीपम् खड्गरूपं त्रिभुवननिलयं देवतासु प्रकर्ष खं कल्पवृक्षं मणिमयमकुटं मायास्वरूपम् खं कलचक्रं सकलदिशयशं रामदूतं नमामि इन्द्रदं जलनिधृकलनं सौम्यसाम्राज्यलाभम् सिद्धयोगं नतजनसदयन् आर्यपूजार्चितारम् सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् स्वरूपं सकलदिशयशं रामदूतं नमामि साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं सत्यगीतं सकलमुनिस्तुतं